यः अस्माभिः शारदायाः स्थूलरूपपर्यन्तं तत्स्थूलरूपपर्यन्तं तत्त्वस्वरूपपर्यन्तं तत्त्वस्वरूपपर्यन्तं च अवरोहमारोहं च विदधत् एतदपि सूचितम्। ह्यः आरोह अवरोह इति तत्र स्थूलं सूक्ष्मात् भवति स्थूलपर्यन्तम् अवरोह, आरोहः भवति सूक्ष्मात् स्थूलात् सूक्ष्मपर्यन्तं भवति आरोहः। तद्य अस्माभिः विचारितं साधकानाम् अनुष्ठानावशेषकाः तेषु मन्त्रदेवतायाः स्वरूपतः स्थूलपर्यन्तम्, ततः स्वरूपपर्यन्तं च अवरोहारोहवृत्त्या अनुसन्धानं कार्यम् इति। किं च शारदायाः ईदृशीं स्थितिं वदन् एतदपि दर्शयति। परदेवतायाः तत्तदायतनेषु सुविहितानि विश्वेश्वरमहालक्ष्म्यादिरूपाणि एवमेव प्रतिपत्तव्यानि इति। प्रणाम स्वामी जी। नारायण। अथ विषयादिकं वदन् विषयं तावत् विभज्यते स्थूल इति। तत्र सम्बन्धविधाय विधानप्रयोजनादीनि यत्र विषयः अर्थात् अविधेयः पञ्चप्रकारः अविधेयः। कौन के संग? नारायण। तत् किं पञ्चविधः प्रथमार्धेन विराट सूक्ष्म कारण और अपरः किमासीत् विराट स्थूल कारण स्थूल विषयः सूक्ष्म विषयः और कारण विषयः। स्थूल सूक्ष्म कारण सामान्य विलक्ष सामान्य विषयः। एभ्यः पञ्चविधो अस्य ग्रन्थस्य विषयः। प्रपञ्चसारस्य पञ्चसु अधिकरणेषु स्थूल सूक्ष्म कारण सामान्य इति पञ्चविषयः स चैवं पञ्चविध इत्यर्थः। प्रथमार्धेन अगजडतप इत्यमी वर्णाः आत्मा येषाम् इति समासः। वर्णात्मा अवर्णः वर्णात्मा, तत्र वर्णात्मा अकजटतप इत्यादि अष्टवर्गाः आद्या येषाम् इति समासः। ननु कथं विराड बहुव्रीहि भविष्यति। अवर्ण अवर्ण वर्ण आद्य यस्या अवयवकृप्तिरियं विराट स इति भावः। सचेः समष्टिव्यष्टिरूपो अभिप्रेतः। मूले बाह्ये इति बाह्याविधानं मध्याख्यं पवर्गस्थानं हृदशब्देन हृदप्रदेशग्रहणं तत्र हि दश दिक्क्रमेण व्यापकानां न्यासः। दिक्षु ये चंडी पाठे दिवाकर जी दिग्बंध देवतास्तत्त्वम् इति प्राचीनासु प्रतिषु वर्तते। रम्यन्ते स्वामी जी। चंडी कवचे एकस्तु हरिहर ब्रह्मात्म विरजितं ब्रह्मांड वराह पुराणे हरिहर न्यासोक्त देवता तत्त्वम् अन्गन्यासोक्त देवता मातरः दिग्बंध देवतास्तत्त्वम्। जी। तो इंद्रादिषु अकारादि वर्णानां दश दिक्षु उपरि यथः आहत्य दश दिक्क्रमेण व्यापकत्वं वर्णानाम् अपि भवति। सकारस्तु समासान्त एव। अत्र अभिप्रायान्तरं दर्शयति मध्यशब्द इत्यादिना आख्यायते एभिः अति इति आख्यायते इति
स्थानमूर्त्यादयः मूर्त्याभासः इत्यस्य अत्र बहु विस्तीर्णं निरूपणं वर्तते। अत्र अर्थान्तराः स्थूलसूक्ष्म और कारण सामान्यानाम् अर्थान्तरः भवति नारायण आख्यायते भी इति प्राणादिमात्रभाजाम् आत्मनां भाजाम् आत्मनाम् अनभिव्यक्तानां त्वगादिसङ्घात योगात् चैत्रमैत्रादितया ज्ञानं व्यवहारश्च भवति इति भावः इति सूचित इत्युपरि सम्बन्धः यदि न्यासस्थानानि त्वगादिबुद्ध्यः हृदिन्यासो व्यापकन्यासो वा विवक्षिताः यत्त्वमातृकापटले वक्ष्यते हृद् दोर्मूल हृदये दोर्मूलं भवति स्कन्धयोः तेन सह अस्य विकल्पः येषां याथात्म्यम् इति तत्त्वम् यथा धातूनां संघाततया आत्मनां व्यवहारसाधनत्वम् इति तत्तद् अनवरताभिः अत्र मायिनोऽपि स्थानमूर्तिविशेषादिसम्बन्धाभावे अवक्तृत्वम् आशङ्क्य क्रमेण तत्सर्वं सम्पादयति मूर्ति इत्यादिना मूर्त्याभासेन तत्र अमायिनः प्रपञ्चोत्तीर्णस्यापि तत्र निरवयवत्वात् मूर्त्यादिभावः न सिद्ध्यति अत्र मूर्त्याभास इति मूले पदम् आगच्छति मूर्त्याभासः मूर्त्याभासेन दुग्धाब्दौ झषशङ्खसमाकुले मरुत्सङ्घट्टनोत्कीर्णलहरी कणशीतलैः स्थानेष्वपि कृतविचिन्त्य समावेदन् वक्तारम् अजमव्यक्तं मायिनं विभुं ते अर्थात् ये त्रिदेवाः ब्रह्म विष्णु महेश्वराः यद्वा समे ते समावेदन् त्रिमूर्तयो अस्य मुनयः सूचिताः छन्दस्य देवी गायत्री अत्र मूर्तिः मायाशक्तिबीजं मूर्त्याभासेन मूर्तिः मायाशक्तिबीजम् अर्थात् हृल्लेख तत्र आसमन्ताद् भासते आभास इति प्रणवः तेन मन्त्रेण विग्रहीभूतेन दुग्धाबधौ अनन्तभोगैः शयितम् इति अन्वयः सर्वेश्वरप्रणवोपाधिकम् इत्यर्थः तत्र हरिओम् इति सर्वेश्वरप्रणवः हरिलेधा और प्रणव इत्यनयोः अनयोः ऐक्यं कृते सति तत्र शक्तिप्रणवः उद्ध्रियते शक्तिप्रणवः हकार रकार ईंकार ओंकार अर्थात् हरिओं तत्र यकारः भविष्यति हरिओं इति सर्वेश्वरप्रणवः ते समाविदन् ते नाम त्रिदेवताः समाविशन् देवतात्रय विषकल्पनार्थं तत्र त्रिविधो मातृकान्यासः शरीरोत्पत्त्यर्थ अर्थन्यासः अर्थन्यासः मातृकान्यासः त्रिप्रकारः भवति सृष्टिन्यासः संहारन्यासः सृष्टिन्यासः स्थितिन्यासः संहारन्यासः तो सर्गन्यासः अर्थात् सृष्टिन्यासः उत्पत्त्यर्थन्यासः साधकस्य शरीरं वर्णात्मकं स्यात् यथा भगवती शारदाम्बिका वर्णविग्रह तथैव तस्य यथा अस्माभिः ध्यानश्लोके पठ्यते पञ्चाशत् वर्णविहितैर्वेदवदनतो पादयुकुक्षिपक्षो तद्दिव्याः मूर्ते दिव्याः विग्रहेपि एवं वर्णानां न्यासः भवति स्वशरीरेपि एवमेव न्यासः भवति साधकशरीरे देवात्मनः तादात्म्यस्थित्यर्थ न्यासस्थितिः आदौ साधकस्य वर्णात्मकविग्रह उत्पादनाय भवति सृष्टिन्यासः और तत् संहर्त्यान्यासः भवति तद् वक्ष्यति मूलाधारात् स्फुरिततडिताभा इत्यादि शुद्धन्यासेन सकलीकृत्य इत्यादि ततः तद् संहृत्य अर्थन्यासः संहारार्थं न्यासः संहारार्थन्यासः तच्च तत्रोक्त चतुर्विधलिपिन्यासः तत्रैकः सानुस्वारः सविसर्गः और विसर्ग न्यासं विना एव और केवलं लिपिः विसर्ग न्यासोपेता विसर्ग और अनुस्वारोपेता चतुर्विधलिपिन्यासानां
साधकशरीरे देवतात्मनः तादात्म्यस्थित्यर्थ न्यासः स्थितिन्यासः सोऽपि त्रिविधः वर्णात्मकं विग्रहम् उत्पादयितुं सर्गन्यासः साधकस्य स्थित्यर्थं साधकशरीरे देवतात्मनः तादात्म्यस्थित्यर्थं स्थितिन्यासः सोऽपि त्रिविधः लिपिन्यासानां सोऽपि त्रिविधः अनैश्वर गुणसंहार प्रधानः संहारन्यासः अनैश्वर्य तत्र ऐश्वर्य संहारन्यासे यथा सर्वज्ञात्मने ईश्वराय नमः तत्र पंचविधन्यासः भवति तत्र अनैश्वर्यादि गुणानाम् ऐश्वर्यम् अनैश्वर्यं तत्र धर्म अधर्म ज्ञान वैराग्य ऐश्वर्यम् अनैश्वर्यम् अनैश्वर्य व्यावर्तनाय संहार प्रधानः संहारन्यासः ऐश्वर्य गुणोदय प्रधानः सर्गन्यासः तत्स्थिति प्रधानः स्थितिन्यासः ऐश्वर्यस्य अनैश्वर्य गुणानाम् अपाकरणाय भवति संहारन्यासः तर्हि एव श्रीविद्याक्रमे महाकूटशी उपासकानां कृते सर्वादौ संहारन्यासः तदनन्तरं सृष्टिन्यासः तदनन्तरं भवति स्थितिन्यासः सर्वात् क्रमः एवमेव त्रिविधः क्रमः अनैश्वर्यादि गुणसंहार प्रधानः संहारन्यासः ऐश्वर्य गुणोदय प्रधानः सर्गन्यासः सर्गन्यासः तत्स्थिति प्रधानः स्थितिन्यासः तत्स्थिति प्रधानः स्थितिन्यासः तत्र ऐश्वर्य गुणोदय प्रधानो यं न्यासो अभिप्रीयते गुणोदयार्थत्वे अपि अस्य आद्यत्वात् गुणीयुदयः गुणोदयार्थत्वे अस्य आद्यत्वं गुणीयुदयार्थत्वम् अपि अस्य न्यासस्य अर्थत्वं कल्पनार्थत्वम् इत्युक्तम् एतावता सृष्टि स्थिति और संहार इति न्यासानां प्रयोजनं प्रतिपादितम् यकारादित्वं स्यात् परमात्ममायादिक्रमोपपत्ति सर्वत्रैव सामान्य विशेषात्मकं हीति कलाभिप्रायम् ही शब्देन आगमोपपत्ति सिद्धम् एतदिति सूचितं न्यासेन उत्पाद्यते इति यद्यपि समष्ट्यात्मकं देवता शरीरं किन्तु साधक शरीरे न तथा रूढि समष्ट्यात्मकं देवता शरीरं सर्वव्यापकः साधक शरीरम् अपि व्याप्नोति प्रदन्यासस्य किं प्रयोजनं तथा न रूढि साधक शरीरे तथा न रूढि तत्र साधकस्य शरीरे तत्र अहं ममत्वादि अभिमान दार्ढ्येन तत्र देवतायाः व्याप्तिः न भवति तत्र वर्णादिन्यासं विना इत्यर्थः यद्वा तत्र समष्टि शरीरतया न रूढिः यद्वा तत्र समष्टि शरीरतया न व्यष्टि शरीरे देवता शरीरं व्यष्टि शरीरं एव भवति सर्वरूपमयी देवी सर्वं देवीमयं जगत् ततोऽहं विश्वरूपां तां नमामि परमेश्वरी भगवत्या विश्वरूपत्वात् समष्टि शरीरे तस्य व्याप्तिः मापि स्यात् नापि स्यात् इति वैकल्पिको अर्थः समष्टि शरीरतया न रूढि तदर्थं तस्य सन्निधानं न्यासेन उत्पाद्यते सर्वव्यापकस्य परमात्मनः व्यष्टिशरीरेऽपि न्यासम् उत्पादयितुं न्यासादि अनिवार्यत्वम् न च संहारक्रमेण साधकशरीरसंहृत्यर्थं संहारन्यासोऽयं विवक्षितः उभयोरप्यात्मन्येव तत्र साधकशरीरे तत्र देवता शरीरत्वा आरूढ अवयवं संहारः यत् साधकशरीरे देवताया व्याप्तितः उपरि प्रोक्तं साधकशरीरे यद् अनैश्वर्यादिगुणानां गुणानि भवन्ति परिचिन्नत्व अणुत्व इत्यादि गुणानाम् अपाकरणाय न्यासः संहारन्यासः क्रियते साधकशरीरस्य देवताशरीरत्वरूढः अवयवं संहारः तदा च सामान्यतो देवताशरीरतः अवगतौ मातृकाया तत्संहार संभवः मातृकाक्षरेण तत्र अकारादि मातृकाणाम् उत्तमाङ्गे ककारानि दक्षबाहु चकारस्य उच्चवर्गस्य वामबाहु इत्यादि रीत्या देवता शरीरावगतिर्भवति मातृकाणाम् तत्र साधकशरीरस्य देवता शरीरे यत् शरीर आरूढावयवत्वं यत् भवति तदपगच्छति कथं संहारन्यासे तदा च कृत्स्नस्य साधकशरीरस्य संहार्यत्वात् तस्य तदधिष्ठान
साक्षितरूपे देवता तत्त्वे संहार इति ज्ञेयम्। ये साधकशरीरस्य यत् ऐश्वर्यादि अनैश्वर्यादीनां गुणानां तत्र संहारः भवति, तो तस्य शरीरस्य का गतिर्भवति तत्तु उक्तं। तदधिष्ठानसाक्षिचिद्रूपे देवतातत्त्वे संहारः इति ज्ञेयम्। तत्र एवं ये जीवनमुक्तानां यथा प्रतिविज्ञानदये प्रोक्तं चैत्यमानेषु देहादिषु चिदात्मैक्यप्रतिपत्तिदार्ढ्यं जीवनमुक्तिः, तत्र देहादिषु चैत्यमानेषु अपि चिदात्मैक्यप्रतिपत्तिदार्ढ्यं भवति। कथं? संहारेण न्यासादिभिः। चिंता तावद् उभयथापि शक्यतः, किंतु संहार संस्कार एवमेव स्यात्। सर्वादौ संहारः आगम प्रामाण्यादिति भावः। यदापि आगम प्रामाण्यं, तत्र आगम प्रामाण्ये स्वकीयं तत्र स्वबुद्ध्या किमपि न उह्यते। आगमेषु ग्रन्थे लिखितं गुरुवाक्यं यथा गुरुवाक्यं प्रत्यक्षं गुरुवाक्यं भवति, आज्ञा गुरूणां व्यभिचारणीया, तद्वद् आगमशास्त्रेऽपि परमेश्वरस्य आज्ञा वत् आगमशास्त्रं प्रामाण्यं भवति। यद्यपि देहोत्पत्त्यर्थो मातृकान्यासः, देहोत्पत्ति वर्णात्मक देहस्य उत्पत्त्यर्थं मातृकान्यासः, यदापि देहोत्पत्त्यर्थो मातृकान्यासः वक्ष्यते तत्र उक्तचतुर्विधलिपिन्यासानाम् इत्यादि तत्रापि समानमेतत्। उक्तचतुर्विधलिपिन्यासः लिपिन्यासानां चतुर्विधत्वम् अपि बहुभिः भिन्नभिन्नरूप्या स्वसम्प्रदायक्रमानुसारेण व्याख्यातम्। न्यासान्तरे अपि एतत् सर्वथा यथा योग्यं युज्यम् इति प्राणादिकरूप सूक्ष्मादिकथनम् इति। प्राणायाम परमात्मनः प्राणादयः सूक्ष्मकारणसामान्यसाक्षिणः सूक्ष्मादयः इति न अनुपपन्नम्, अर्थात् उपपन्नमेव। तस्य प्रथमस्यैव तावत् विवरणम् एकवारम् अस्माभिरधीतं, तथापि स्थूलानि खननन्यायेन पुनः अस्य विवरणम् अध्येष्यामः। तेन विना इति ये कारण सामान्य साक्षिणः सूक्ष्मादय इति न अनुपपन्नम् इत्यर्थः, अर्थात् उपपन्नम् इव। प्राणायाम पर प्राणं प्राणः माया परमात्मनः, प्राणायाम प्राण माया परमात्मनः प्राणादयः सूक्ष्म कारण सामान्य साक्षिणः सूक्ष्मादयः इति न अनुपपन्नम्। प्राणादि रूप सूक्ष्मादि कथनम् तेन विना इति स्थूलादीनां केवलत्वे अपि एकैकांशेन मिथः समावेशो अस्ति एव इति भावः। एकेकेन केवलांशेन, केवलं प्राणेनैव, केवलं मायया एव, केवलं परमात्मनः तत्र सूक्ष्मकारणसामान्य साक्षिषु केवलेपि एकैकांशेन मिथः समावेशो अस्त्येव इति भावः। विराजोऽपि सर्वात्मत्वात्। विराजः सर्वात्मा, विराट विराणात्मा स्थूलमात्राभिमानी मानिनी अपि देवता कृत्स्नैव स्यादिति भावः। विराट इत्यस्यापि सर्वव्यापकत्वं सर्वात्मकत्वं तत्र आगमिका स्वीकुर्वन्ति। प्राणबुद्धिदा विश्वं विराट रूपेण पश्येत् भेदमेते अकार उकारे उकार तत्र प्रविलापनं न भवति। इतो हि आगमिकानां मते विश्वादीनां विराट हिरण्यगर्भ तेजसादीनां सर्वेपि येषामपि सत्ता स्वीक्रियते, पारमार्थिकी सत्ता स्वीक्रियते, न तु प्रातिभासिकी सत्ता। स्थूल देहस्य देहगतस्य गत एव चिदांशः प्राणादीनां तस्मिन् आसक्तिं विदधत् तद्युतिं प्रतिबध्नाति इति भावः। तस्मिन् आसक्तिं विदधत् स्थूलदेहगत एव कश्चिदंशः प्राणादीनां तस्मिन् आसक्तिं विदधत् तद्युति तत्
तत् च्युतिं प्रतिपदनाति इति भावः। तद्द्युतिं वा च्युतिं वा तत् च्युतिं प्रतिपदनाति। तो शरीरस्य च्युतिः तत्र शरीरः निष्प्राणः न निपतति, अत एव स्थूलदेह प्राणादिभ्यः तस्मिन् आसक्तिं विदधत् प्राणाः स्थूलशरीरं व्याप्नुवन्ति, तेन तद्द्युतिं प्रतिपदनाति इति भावः। अन्नादिशब्दवाच्या इति अन्नमयं वै सौम्यमना, अन्नमयः प्राणमयः इत्यादीनां अन्योन्य श्लेषेण शरीरस्य स्थितिर्भवति इति विवरणकारः। तत्तु वक्ष्यति अन्नप्राणशब्देन इन्द्रियादिप्रवृत्तिकारणम् अन्नमुच्यत इत्यादि। तत्र पक्षे हृतक इति प्राणबुद्धिजीवानां वा ग्रहणं स्यात्। तो अन्नम् इति पदेन केचन प्राणशब्देन इन्द्रियादिप्रवृत्तिकारणं महमन्नादु तत् प्राणशब्देन तत्र पक्षे हृतक इति प्राणशब्देन इन्द्रियादिप्रवृत्तिकारणम् अन्नम् उच्यते। अन्नं प्राणे अन्नम् इति अन्न एव प्राणपर्यायः। तत्र पक्षे हृतक इति प्राणबुद्धिजीवानां वा ग्रहणं स्यात्। स्थूलसमावेशिनां तु इतरेषाम् इहाविशेषं वा इत्यभिप्रायिणाः अस्मिन् पक्ष इति बिन्दुनादादिभिः सर्ववर्णानां बीजबिन्दुनादशक्तिशान्त शान्तांशसंयोगात् इति भावः। स्पष्टम्? अरे पट्टदम् जी फाइनल नंबर में दिखाऊंगे। सौस्थानिकानुष्ठान जी स्थानिकानुष्ठान इति तत्स्थानं साधकस्य स्वस्थावस्थतया तद उचित काल संभवा उत्थानं तथैवावश्यकाया वश्यपार्यांत कार्यान्तरोद्युक्तावस्थतया तद उचित वसरा योगः स्नानाद् इति स्नानतर्पणोपस्थान पूजास्तुति नमस्कार पवन सपर्या नित्य सेवारंभ रंभावसान मंत्रोद्धार व्याख्यान श्रवणादि ग्रहणम स्नानादीनां पृथग उपादानादेत तदवतीयते सौस्थानिकम् औत्थानिकं च देह शुद्ध्यादि योग जप पर्यन्तं प्रदानं कर्म विवक्षितम् इति तेन स्नानादीन्युभयोरवस्थयोर्न विद्यन्ते भोजने तु स्नानतो विशेष इत्याह भोजन काल इति मातृकाया स्वप्रधानत्वे मंत्रांतरशेषत्वे अपि समानमेतत् सर्वं भवति किंच मंत्रांतराणाम् अपि न्यास भेद संभवे संस्थानिकादिश रीते अनुसर्तव्या देश कालाद्यपेक्षयति संस्थानिकेऽपि कुदेश संभवे सर्वं लघ्वनुष्ठेयम् औत्थानिके अपि पुण्याय तन संभवे सर्वं विरदमनुष्ठेयम् इत्याद्य अवबोध्यम्। सुस्थानिकम् इत्यस्य स्वस्थानम् अथवा सौस्थानिकानुष्ठानम् सुस्थानं साधकस्य स्वस्था अवस्थतया यथा योगसूत्रे तदादिष्टुः स्वरूपे अवस्थानं स्वरूपे अवस्था एव स्वस्थावस्था। तत्र सौस्थानिकानुष्ठान इति तदुचितकालसम्भवः। यस्मिन् काले स्वस्थतरः भवति तदानीम् अनुष्ठान तस्यैव कार्यान्तरोयुक्तावस्थतया अवसरा योगः। उत्थानं सौस्थानिकम् उत्थानं तत्र सौस्थानिकानुष्ठानं तत्र केषाञ्चित् मते सुष्ठुस्थानं वर्तते, केषाञ्चित् मते अनुष्ठानाय साधकस्य स्वस्थावस्थतया उचितकालसम्भवः। उचितकालः अग्रे तत्तत् प्रयोगेषु वक्ष्यमाण कस्मिन् देशकालादीन् संशोध्य तत्र स्वस्थानिकम् इत्यस्य व्याख्या क्रियते। स्नानादीनि स्नानतर्पण उपस्थान पूजा स्तुति नमस्कार सवन सपर्या नित्य सेवारंभ अवसानं मंत्रोच्चार व्याख्यान श्रवणादि ग्रहणम्। स्नान इत्यनेन तत्र स्नाने सर्वेषाम् आदि इत्यनेन
स्नानः आदिः स्नानम् आदिः येषां स्नानादि तत्र किं स्नानम् आदिः स्नानादीनि स्नानः स्नानानन्तरं तर्पणं क्रियते यत्र स्नानादिकं नद्यादिषु तर्पणं क्रियते तदनन्तरं सूर्योपस्थानं क्रियते पूजनं तत् पूजनं क्रियते स्तुतिपाठः क्रियते नमस्कारः दण्डप्रणामाः क्रियन्ते सवनं प्रातः सवनं मध्याह्नसवनं तृतीयसवनं तत्र अग्निहोत्रादिकं क्रियते सपर्या भवति मूर्तस्य विग्रहस्य यन्त्रस्य वा तर्पण सपर्या क्रियते उपचारेण पंचोपचार षोडशोपचार चतुष्षष्ट्युपचारादि महाराजोपचारादिभिः नित्यसेवारम्भावसान नित्यसेवा भवति नैमित्तिकसेवा भवति तो नित्यसेवाया आरम्भः तदनन्तरं तस्य अवसानम् आरम्भः भवति तत्र देवता आवाहनादिकम् आवाहनस्थापन अवगुण्ठनादिकम् आरभ्य देवतायाः मङ्गलानीराजनं पुष्पाञ्जलिपर्यन्तं भवति अवसानम् तदनन्तरं मन्त्रस्य उद्धारः जप इत्यादिकं व्याख्यामन्त्रस्य व्याख्यान मंत्रोद्धार व्याख्यान श्रवणादिग्रहणं मंत्रोद्धार मंत्रस्य व्याख्यानं मंत्राणां श्रवणं व्याख्यानस्य श्रवणम् एतावता स्नानादीनि इति पदेन निर्दिश्यन्ते स्नानादीनां पृथगुपादानात् एतदवसीयते केवलं स्नानमेव तावत् न भवति सौस्थानिकम् औत्थानिकं च देहशुद्ध्यादि योगजपपर्यन्तं प्रधानं कर्म विवक्षितं सौस्थानिकम् औत्थानिकं च ये औत्थानिकमस्य साधारणो वर्ता एवमेव भवति श्रीमान् साधकः कल्य उत्थाय और आसन शयनतले एव स्थितः स्वमूर्ध्नि गुरुं द्विभुजं अत्र पुस्तकमुद्रा अंशित पुस्तकमुद्रा युतं द्विबाहुं द्विभुजं गुरुं प्रणम्य तस्य चरणयुगलात् विनिर्गतेन अमृतेन स्वात्मानं परिप्लुतं विभावयेत् तत्र व्यौत्थानिकम् अर्थात् सौस्थानिकम् औत्थानिकं च देहशुद्ध्यादि योगजपर्यन्तं प्रधानकर्म एतावत् मुद्रा संपद संपदा मुद्रा इति किम् न पुस्तकमुद्रा चिन्मुद्रा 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 ये पराम्बां गुरुबुद्ध्या उपासते तेषां कृते पुस्तक ये किं वदति अगलङ्कशशाङ्काभा रक्षा चन्द्रकलावती मुद्रा पुस्तकलसतबाहु पातमां परवाकला तो परमकलायाः एव गुरुरूपत्वं भवति तादृशं तत् सौस्थानिकम् और व्युत्थानिकं सौस्थानिकम् औत्थानिकं देहशुद्ध्यादि योगजपपर्यन्तं तो तत्र आवश्यकोपाधिनिवर्तनं स्मार्तेन विधिना आवश्यकोपाधिं निवर्त्य इत्यादीनां सर्वेषां सौस्थानिके अन्तर्भावः शक्यते तदनन्तरं स्नानादीनि अवस्थयोर्न विद्यते तो प्रधानं कर्म विवक्षितं प्रधानकर्मानन्तरं कर्मं विना स्थानादि उभयोः अवस्थयोः न भिद्यन्ते अर्थात् यथावत् स्थानादीनाम् अपि तत्र व्युत्थाने भोजने तु स्नानान्तो विशेष इत्याह भोजने तु किं स्नातो किं लिखितं भोजने तु स्नानतो विशेषः तो इत्याह भोजनकाले स्नानभोजनादिकाले अत्र स्नानपर्यन्तानां प्रधानकर्मत्वं स्नानादि उत्तरवर्तिनां भवति अप्रधानत्वं मातृकायाः स्वप्रधानत्वे मन्त्रान्तरशेषत्वेपि समानमेतत् सर्वं भवति किञ्च मन्त्रान्तराणाम् अपि न्यासभेदसम्भवे संस्थानिकादिषु एषा रीतिः अनुसर्तव्या स्वस्थानम् इत्यादि स्वासनम् उपविश्य यत्किमपि क्रियते तत्रापि एषा एव रीतिः अन्य अर्थात् मन्त्रान्तराणां मातृकाक्षर व्यतिरिक्तानां मन्त्राणां विषयेपि एवमेव ऊहनीयम् देशकालाद्यपेक्षया संस्थानिकेऽपि कुदेशसम्भवे सर्वं
लघु सर्वं किं वर्तते ओ भोविजी सर्वं जी पाहुजन लघु अनुष्ठेयम् जी सर्वं लघुवन् कुदेशस्थाने यात्रासु तत्र यात्रायाम् अर्धशौचम् इति रीत्या तत्र अर्धमेव अनुष्ठेयम् अर्धं यत् नाम सङ्कोचता तत्र सूक्ष्मेणैव सर्वं निर्वाह्यते संस्थानिकत्वादित्वेषां रीतिरनुमता संस्थानिकेऽपि कुदेशसम्भवे सर्वं लघु अनुष्ठेय कुदेशसम्भवे यत्र कुदेशः भवति यत्र राजबाधः भवति येषां विटानां बाधः भवति तत्र संक्षेपेणैव सर्वं समापितम् अथवा इत्यादि समस्तमन्त्रपारायणी द्वारा द्वारार्थीति समस्त मंत्रपारायणो पारायण द्वारा अथवा तत्र वैकल्पिकेन अथवा वैकल्पिकेन सर्वमन्त्रपारायण अग्रे पठ्यताम् अथवा सर्वमन्त्रपारायण अच्छा अस्य पञ्चविषयाः बहुधा अधिगता न वा सूक्ष्म कारण सामान्य स्थूल सूक्ष्म कारण और कति कति सन्ति प्रकरणाः स्थूलविषयाः सूक्ष्मविषयाः कारणविषयाः अन्यः किं सामान्यविषयः कारण सामान्य स्थूल सूक्ष्म कारण सामान्य तो चतुर्विधा एव सन्ति पठ्यताम् अथवा समस्तमन्त्रपारायणोद्धारात् उद्धारार्था अधिकोक्तिः अथवा तत्र अथवा नाम अत्र किमपि वैकल्पिकेन प्रोक्तम् न केवल मातृकाया एव इह मन्त्रपारायणम् इति समस्तमन्त्रग्रहणं यतो वक्ष्यते तत्तन्मन्त्रभेदेन इत्यादि न च समस्तमन्त्राणाम् एव पारायणं किन्तु तेषामपि मन्त्रपारायणम् इति यस्या मन्त्रदेवताया यो मन्त्रवर्गो वक्ष्यते ब्रह्म सरस्वती विष्णु इत्यादि तथा तेषाम् अवान्तरवर्गोऽपि कृष्णवर्गो नरसिंहवर्ग इति तस्या मन्त्रानुष्ठानविधौ तद्वर्ग जपो मन्त्रपारायणं सकलमन्त्राणाम् अप्ये एकैकस्य वर्गसंसर्ग वैचित्र्यतो यावान् विस्कर तज्जपस्तस्य मन्त्रस्यापि मन्त्रपारायणम् इति न्यासस्थान कथनाद् उद्धारग्रहणम् अत्र मन्त्रपारायण इति न च समस्तमन्त्राणाम् एव पारायणं किन्तु तेषाम् अपि मन्त्रपारायणं नो चेत् न केवलमात्रकया एव एष मन्त्रपारायणम् इति समस्तमन्त्रग्रहणम् अर्थात् मातृकान्यासः तु क्रियते एव वैकल्पिकेन यस्य या मन्त्राः गायत्री और नृसिंहः इत्यादि गायत्री पुरस्चरणकाले ये गायत्र्यानुष्ठानं कुर्वन्ति तैः 24 वारं गोमूत्रं गोमूत्रेण अन्नादिकं भोज्यम् अभ्युक्ष्य सेवनीयं भवति तत्र तेषां पारायणं मन्त्रगायत्र्याः पारायणं 27 मन्त्रेभ्यः यद्वा देवीमन्त्रेभ्यः गुरोः अष्टाक्षर द्वादशाक्षर इत्यादि प्रणवेन वा 12 वारं प्रणवेन अभिमन्त्र्य ओम शुचिः इति सम्प्रार्थ्य अन्नं तत्र भोजनादिकाले मातृकान्यासः स्यात् और वैकल्पिकेन तत्र अथवा इति न केवल मातृकायाः एव मन्त्रपारायणम् अपि समस्तमन्त्रग्रहणम् इह मन्त्रपारायणम् इति समेषामेव मन्त्राणां ग्रहणं स्यात् मंत्रग्रहणे ये मंत्रा यो मंत्रवर्गो वक्षते ब्रह्म सरस्वती विष्णुश्री इत्यादि तथा तेषाम् अवान्तरवर्गोऽपि कृष्णवर्गो नरसिंहवर्गः इति मन्त्रानुष्ठाने तत्र मन्त्राणां वर्गाः भवन्ति कस्य वर्गस्य मन्त्रः दुर्गा हनुमत् दुर्गा गणेश और मंगल इत्यादीनाम् एकस्मिन्नेव वर्गे समाहारः एवम् एव अन्यत्रापि भवति चन्द्रमा बुधः कृष्णः तत्र कृष्णवर्गे तेषां समाहारः
तो तत्र कृष्णमन्त्रस्य अनुष्ठानविधौ तद् वर्गजपो मन्त्रपारायणं तस्य वर्गस्य जपः अकारादि मन्त्रस्य जपः अष्टवर्गेषु तत्र मातृकाक्षराणाम् अनुसारेणैव कृष्ण नृसिंह वराह इत्यादि वर्गाणां भवति निर्णयः तेषां केवलं मन्त्रपारायणं तावत् तत्तत्त्व इष्टदेवतायाः वर्गजपस्यैव अत्र मन्त्रपारायणम् इति पदेन निर्देशः वर्तते सकलमन्त्राणामपि एकैकस्य वर्गसंसर्गवैचित्र्यतो यावान् विस्तरः तज्जपः तत्र मन्त्रस्य मन्त्रपारायणम् इति न्यासस्थानकथनात् उद्धारग्रहणम् सर्वेषां मन्त्राणाम् एकैकस्य वर्गसंसर्गवैचित्र्यात् तत्र सर्वेपि मन्त्राः कश्चित् कस्मिंश्चित् वर्गे कश्चित् अन्यवर्गे स्थिताः सन्ति तेषां भेदाग्रहात् भेदवशात् यावान् विस्तरः तज्जपस्य मन्त्रस्यापि यत् मन्त्रजपे यावत् यत्किमपि विस्तरः वर्तते तत्सर्वम् उत्कीलन उद्धारः किं भवति सर्वादौ उज्जीवनं तत्र मन्त्रस्य सर्वादौ किं भवति ये शिखा द्रावणं तत्र मन्त्रस्य उत्कीलनं सञ्जीवनम् और प्राणनं सञ्जीवनम् उत्कीलनम् इत्यादीनां यथा अत्र भवति जपे जपे यद्विस्तरः मन्त्रस्य मन्त्रपारायणेऽपि तद्वदेव भवति मन्त्रपारायणम् इति न्यासस्थानकथनात् उत्थारग्रहणं मन्त्राणाम् उत्थारः मातृकायाः मन्त्रपारायणं तावत् द्वितं तो एतावता यस्य मन्त्रस्य कृष्णनृसिंहादि मन्त्राणां यस्मिन् वर्गे एतेषां मन्त्राणां स्थितिर्भवति तावत् मात्रस्य पारायणम् इति प्रोक्तं तावत् मात्रस्य मन्त्रपारायणम् इति नाम भवति किन्तु मातृकापारायण इति पक्षे मातृकायाः मन्त्रपारायणं तावत् द्विप्रकारं स्वराणां पारायणं व्यञ्जनानां पारायणं तत्र प्रथमम् आपठ्यते प्रथमं स्वरपारायणम् उच्यते अपचटतपयादि अपचटतपयादि इत्यादि अपचटतपवर्ग संबंधी भिरिति षट्सु समासो बुद्धतः किमिह सिद्धं भवतीत्य आह पञ्चाशद्वर्णानाम् इति प्रयोगप्रकारं दर्शयति स्थानेषु इति प्रधानं वर्णम् इति परितः ततां षोडशपुराणां तत्परिवारत्वम् अपि सूचितं तस्मिन्मात्रकां विन्यस्ये तदार अब्दव्यं जपेत् जप्रिय इत्येकं वाक्यं ध्यायेत् इति न्यासस्थानेषु तदित्यो बोधभ्यं वर्णानां तेजोरूपेण शक्तिरूपेण रेखारूपेण वै वा ध्यानम् ॐ नमः इत्यादि प्रणवपुटित नमोऽन्तवर्णोपादानेन सर्वमन्त्रन्यासविधा वप्येवं तदीयवर्णपदादिप्रयोगे इत्यपि दर्शितम् ॐ नम इत्यत्र जगन्यपक्षोऽपि सूचितः न्यासादिव्यजपध्यानग्रहणं यद्वा तर्पणपूजा होमादीनामपि ग्रहणं ननु पदा पुनरे तन्न्यासादिकार्यम् इति उच्यते मातृकान्यासविधौ वर्णन्यासे कृते यदा पौनरेतन्यासादिकं कार्यम् एतावता यत् न्यासादिकं भवता उच्यते स्वरन्यासः व्यञ्जनन्यासः तत्कदानीं क्रियते ननु तत्र शङ्का क्रियते तो न्यास इत्यनेन जपध्यानस्य अपि ग्रहणं भवति न्यस्तगात्रः एव शरीरे विश्वरूपस्य परमेश्वरस्य व्याप्तिम् अनुसन्धातुं शक्नोति अत एव न्यासम् अनिवार्यम् तो न्यस्तगात्रः जपेत न्यस्तगात्रः ध्यानादिकं कुर्यात् यद्वा तर्पण पूजा होमादीनामपि ग्रहणं न्यासमात्रेण न्यास यथा स्नानादि इति उक्ते सति स्नानम् आरभ्य और देवता विग्रहस्य विसर्जन क्षमापन आरार्ति पुष्पाञ्जलि पर्यन्तानां ग्रहणं भवति तद्वद् न्यास इति उक्ते सति तर्पणपूजा होमादीनामपि ग्रहणं भवति इदानीं शङ्का क्रियते कदा पुनरेतन्यासादिकार्यम् उच्यते मातृकान्यासविधौ वर्णन्यासे कृते पारायणन्यासः यदि वर्णन्यासः मातृकान्यासविधौ पुरा यत् उक्तं तया रीत्या यदि क्रियते अस्य नाम पारायणन्यासः भवति सर्वेषामेव यदा न्यासः क्रियते सर्वेषामेव पारायणं भवति
सर्वेषां वर्णानां वक्ष्यति च तत्तदक्षरन्यासे तत्तत्पारायण न्यास पारायण व्यास विस्मर तत्तत् अक्षर पारायणस्य पारायण पारायण व्यास्य पारायणस्य तत्तत् पारायण व्यास्य विस्मरणम् इति मंत्रजपे कृते तत्पारायण जपः ध्यानकाले ध्यानम् इति अथ व्यञ्जनपार इति विधौ वर्णन्यासे कृते पारायणन्यासः भवति अस्य विस्मरणम् इति तत्तदक्षरन्यासे तत्पारायण व्यास्थ तत्पारायण इति अत्र अशुद्धम् मुद्रितम् अत्र यथाप्यशुद्ध्या अर्थः सम्यक् न लगति सर्वे वा सर्वत्र प्रयुक्तव्य विन्यस्य इति विन्यस्य विस्मरणम् इति मातृका जपे कृते तत्पारायण जपः तत्तदक्षरन्यासे तत्तत् पारायण व्यास्य भवतां पार्श्वे ग्रन्थः किं वर्तते पारायण व्यास्य तत् पारायणस्य विस्मरणम् इति वर्णन्यासे कृते पारायणन्यासः यदि पारायणन्यासं मातृका जपे कृते तत्पारायण जपः पारायण जपः मातृका जपे मातृकायाः मातृकानां न्यासानन्तरं तस्य अविस्मरणम् इति स्यात् ध्यानकाले एव ध्यानं न्यासस्य जपकाले ध्यानकाले न्यासकाले यत् इदानीं जप ध्यान न्यासात् जप ध्यान ग्रहणम् अपि न्यासं जपापि न्यासः ध्यानमपि न्यासः एतेषाम् अपि ग्रहणं न्यासपदेन भवति तद्वैकल्पिक मातृका जपे कृते तत्पारायण जपः मातृका अकारादि क्षकारान्त मातृकाणां जपः क्रियते तस्य पारायण जपः अत्र न्यास इति पक्षे जपः तत्र इदानीं मातृकाक्षराणां शरीरे न्यासः क्रियते तदानीं न्यासः मातृकाणामेव पारायणं न्यासः भवति जपः भवति ध्यानकाले एव ध्यानं तत्र ध्यानं मूर्तमपि स्यात् इन्दुकुन्दावदातां मच्छां कल्पामतुच्छां स्तनवरजगनां भारतीं तां नमामि ईदृशं वा ध्यानं स्यात् अस्मिन् ध्याने पञ्चाशद्वर्णभेदैर्वेद वदनतो पादयुक्कुक्षिपक्षौ इति अस्मिन् मातृकाः न्यासस्थानानि उक्तानि यदानीं मातृकाक्षराणाम् उपरि एकवारम् आगतः तत्र नित्याषोडशकारणवे मंत्र जप समकालिकम् एव मातृकाभिः साधकशरीरं समाविष्टं भवति व्यञ्जनपारायणक्रम इत्यादि उक्तैरिति स्थूलं विषयम् आहत्य अत्र शेषः विविधरचनामित्या अयम् आशयः एकारोऽपि व्यञ्जन एतावता स्वरन्यासः प्रोक्तं स्वराणां न्यास उत्तमाङ्गे भवति शिरसि ललाटे चक्षुषि और श्रोत्रयोः नेत्रपुटे कपोलयोः ओष्ठयोः दन्तौ जिह्वाग्रे और कंठे तत्र षोडशस्वराणां न्यासः भवति तत् कथं करणीयं कदानीं करणीयं न्यासैतिपदेन किम् अभिप्रेतम् इति सर्वं तत्र एतावता मीमांसितम् अकव्यञ्जनपारायणक्रमः पुरा प्रोक्तं द्विविधो हि न्यासः स्वरन्यासः मातृकान्यासः द्विप्रकारः स्वरन्यासः व्यञ्जनन्यासः च अत्र व्यञ्जनपारायणक्रमः भवति स्थूलं विषयम् आह इति अत्र इति शेषः विविध स्थूल विषयम् अत्र एकैकम् अत्र पंचसु स्थूल सूक्ष्म कारण और विशेष स्थूल सूक्ष्म कारण सामान्य इति चतुर्षु एव
इति चतुर्षु एव किं प्रयोजने चतुर्षु एव विषयेषु अत्र ग्रन्थस्य उपनिबन्धनं कृतं। तो इदानीं स्थूलविषयस्य व्याख्या चलति। स्थूलविषयान्तर्गतम् एतत् न्यासः न्यासविधानं। तो यः अकारोऽपि व्यञ्जनत्वेन कल्पनीयः। कथं? यतोहि अष्टवर्गेषु अवर्गः यदि न स्यात् तर्हि अकारः अपि व्यञ्जनत्वेन कल्पनीयः। अ क खादि षड्त्रिंशत् वर्णानां प्रत्येकं षोडशस्वरान् सन्तः। कथम्? अ क ख अकारस्य तत्र स्वराणां विना व्यञ्जनानाम् उच्चारणं न शक्यते। तो एकैकस्य व्यञ्जनस्य एकैकस्य स्वरेण संयोगेन भवति षोडश किं भेदाः षोडशस्वरानुग्रहेण। तत्र ककारस्य क का की कुकु किरि गिरि क्लिरि क्लिरि केकायि कोकौ कङ्कः। तत्र खकारस्य एवं क्षकारस्य क्षं क्षां शिं शिं छुं छुं क्षीं क्षां छुं क्षं क्षां शिं शिं छुं छुं क्षिरीं क्षिरीं खिलरीं क्षिलरीं क्षैं क्षां छुं छां क्षं क्षः इत्यन्तानां भवति सर्वेषां षोडशस्वराणाम् अनुष्वङ्गः भवति एकैकस्य वर्णस्य व्यञ्जनस्य। अत एव अकारस्यापि अत्र व्यञ्जनत्वेनैव स्वीकारः कल्पनीयः। यः अकारोऽपि यः नाम अस्मिन् प्रसङ्गे। अन्यत्र क्वचित् एवं ब्रूयात् अकारः व्यञ्जनं तु सर्वो जनाः प्रताडयिष्यन्ति। अस्मिन् एव सन्दर्भे अकारस्य व्यञ्जनत्वं कल्प्यते कल्पनीयत्वम्। कथं? यथा ककारादिवर्णानां षोडशस्वराणाम् अनुष्वङ्गेन षोडशप्रकाराः भवन्ति, एवमेव अकारस्यपि भवति। अत एव अकारस्य ककारादिवत् व्यञ्जनत्वं स्वीक्रियते अत्र प्रक्रियादशायां। तेषाम् एकैकस्य यथा षट्त्रिंशता योग इति व्यञ्जनपारायणं षोडशविधम्। एकैकस्य षट्त्रिंशत् योगेन व्यञ्जनपारायणं षोडशप्रकारं भवति एकैकस्य स्वरस्य। तत्र प्रथमं ब्रह्मपारायणम्। ओम अम ओम नमः इत्यादि हा गा खा इत्यादि षड्वर्णस्वरे ओम अम ओम नमः ओम अम कम ओम नमः ओम अम खम ओम नमः अम इत्यादि रीत्या षट्त्रिंशत् वर्णविग्रहस्थानेषु षोडशदलानि पदमानि विभाव्य तद्कर्णिकायां तं तं प्रधानं वर्णं विन्यस्य दलेषु एकैकं अनुवहं तत्तद्वर्णयुक्तं स्वरं विन्यस्य तं स्वरं परितः तत्तदसुरानुबद्धान् केवलाकारयुक्तान् खादि षड्त्रिंशत् वर्णान् विन्यसेत् इति प्रकरणार्थः। विसर्गान्तं समानम्। अह इति इत्यन्तं समानम्। तो स्वरपारायणक्रमः अत्र लिखितं स्वरपारायणक्रमः ओम अम ओम नमः इत्यादिवत् तत्र लिखितं व्यञ्जनपारायणक्रमः ओम अम नमः। तेतो हि अकाराव्यञ्जनत्वेन स्वीकृतं। पूर्वम् अम कं नमः ओम अम कं नमः ओम अम खं नमः ओम अम कं नमः इत्यादि क्षकारान्तम् ओम अम क्षं नमः इत्यन्तं भवति व्यञ्जनपारायणक्रमः। पारायणक्रमवद् मन्त्रभेदानमपि अक्षरविरचनारूपत्वात् सोऽपि विरचति अनेनैव सूच्यते। इह तु अकारादिपद्मेषु न न्यासो मन्त्राभेदात्। आकारादिपद्मेषु यदि अकारपदमः तस्य आकारपदमः इकारपदमः एवं षोडशदलपद्मेषु स्वरपारायणे अकारपदमदलेषु न ककाकी इत्यादीनां न्यासो अस्ति। तथापि तथा न्यासो मन्त्रभेदोपपत्तेः इष्यते। तो तत्र अकारपदमदलेषु ककाकी की कुकु इति न्यासः न भवति। अकारपदमदले यतोहि अकाराव्यञ्जनत्वेन स्वीकृतं कल्पितम् अत एव आ हि उ रि रि इत्येव न्यस्यते। इह ब्रह्मव्यापारायणादि समाख्यातो वर्गशः एव प्रयोगो तथा स्वरपारायणम् इति लभ्यते। किंच तत्तद्वर्णेषु तत्तद्मूर्त्यनुसन्धानम् अपि सूचितम्। तो कर्णिकायां परासरस्वती दलेषु ब्रह्मादि षोडशमूर्तयः भवन्ति। ब्रह्म विष्णुः ब्रह्मरुद्र ब्रह्म तत्र ब्रह्म एवं
ब्रह्म षोडशमूर्तयः यद्वा षोडश स्वर सम्बन्धेन षोडशमूर्तयः। अत्र तु षोडशमूर्तयः एवं लिखिताः। ब्रह्म सरस्वती विष्णुश्री रुद्र उमा एवं रुद्र उमा सर्वेश्वर रुद्र उमा सर्वेश्वर ब्रह्म सरस्वती विष्णुश्री रुद्र उमा सर्वेश्वर एतान् आहत्य भवन्ति सप्तवर्गाः सप्त देवताः। उक्तं पारायणमन्त्रान्ते तान् मन्त्रान् उच्चार्य न्यासादिकं कर्तव्यम् इति अलम् अनन्तवैखरी तदर्थरूपस्थूलप्रपञ्चनेन। पठ्यताम् अग्रे पठ्यताम्। जी जी। इमामेव रीतिं समस्तमन्त्रेषु अपि दर्शयति। अस्मिन् अस्मिन् इकारयोगः अस्मिन् पारायणे प्रतिदिनं षट्त्रिंशद्वर्णानाम् अकारयोगः इत्येव भेदः। प्रतिदलं षट्त्रिंशद्वर्णानां षट्त्रिंशद्दलेषु एकैकस्मिन् वर्णे अकारस्य योगः भवति। अम् आम् नमः अह आम् नमः इत्यन्तम्। अस्मिन् इकारयोगः अह आम् नमः इ अम् इम् अहम् नमः एवं उत्तरेषु अपि ज्ञेयम्। अथ इमामेव रीतिं समस्तमन्त्रेषु अपि दर्शयति पारायणक्रमवत् इति। उक्तपारायणक्रमवत् मन्त्रभेदानामपि पारायणस्य अक्षरविरचना रूपत्वात् सोऽपि पारायणक्रमो विरचिता इत्यनेन सूचित इति सोपस्कारं योज्यम्। उपस्कारेण सह तस्य योजनं क्रियते। पारायणक्रमः विरचिता इत्यनेन सूचिता इति सोपस्कारं योज्यम् अर्थात् पारायणम् उपस्कारपूर्वकम् अस्य योजनं क्रियते। अत्र अगजटकपादी तत्सतमन्त्रसम्भाविनो वर्णाः मुखबाह्वादिशब्दात् तत्तद्वर्णस्थानपरा अयं भावः समस्तमन्त्रेष्वपि तत्तद्वर्णस्थानेषु यावद्वर्णदलानि पदवानि विचिन्त्य कणिकायां तन्तन्वर्णन्दलेषु तद्वर्णयोगिनं सर्वान् तत्तद्मन्त्रवर्णान् विन्यसेत् इति अग्रे पठ्यताम्। यद्वा वैकल्पिकेन अत्र न्यासभेदाः सन्ति। यद्वा समस्तमन्त्राणां सामान्यतो अयमुद्धार इक्तरे सारायणक्रमवलयिति तोऽपीति समन्त्रभेदोऽपीत्यर्थः। अत्र तु सुखवाहादिशब्दैः सर्वमन्त्रेषु मुखबाहुवाक् मुखे भवति अकारादि अहकारान्तानां बाहु इत्यनेन दक्षबाहु अतिरिक्तवर्गः वामबाहे बाहौ च वर्गः। अत्र तु मुखबाहुवादिशब्दैः सर्वमन्त्रेषु तत्तद् अवयवन्यासभाजः तत्तद्वर्णः गृह्यन्ते। तो मुखबाहुवादिशब्दैः यस्मिन् एकतु मुखबाहुवादि प्रपञ्चन्यासः तु यथोक्तं भवति। अन्यत्र यस्य वर्णस्य यत्र स्थानं तत्रैव तस्य न्यासः विधेयः। इति अत इति समस्तमन्त्रोद्धारनन्तरम् इत्यर्थः। उक्तैरिति स्वरपारायणतया व्यञ्जनपारायणतया चोक्तैरीति च उक्तरीति भावा वर्णवर्गैरित्येतस्य विभ्रते मन्त्रवर्गैरिति कदा पुनः तत्तन्मन्त्रपारायणम् इति उच्यते यदि तावत् तन्मन्त्राणां वीर्याभरणार्थम् एतत् स्वतन्त्रतया कर्तव्यं मातृकाव्याप्ति अनुस्मरणार्थत्वे तु संन्यासविधौ स्यात्। यदि पुनः तत्तन्मन्त्रविभूत्यर्थं तदा तत्तन्मन्त्रपुटितमातृकान्यासानन्तरम् एतत् कार्यमिति अलमित्यादि स्थूलविषयोपसंहारः अन्यदप्येवंविधं शक्यं वक्तुमित्यलमित्यनेन सूचितं। तेन सप्तभिर्वर्णैः वर्गैरिति श्रद्धाप्रत्ययोऽपि अपि सूचितः। श्रद्धा प्रचयोऽपि सूचितः।
मन्त्रपारायणेन किं भविष्यति तत्तदमन्त्राणां वीर्याधानं मन्त्रवीर्यं भवति मन्त्रवीर्येण मन्त्राः जागृता भवन्ति मन्त्राणां शक्तिः यदा कथ्यते मन्त्राः नमः शिवाय इत्यस्य वामदेव ऋषि ओम बीजं नमः शक्ति शिवाय इति कीलकम् तो नमः इति तस्य वीर्यं भवति शक्तिः भवति मन्त्रवीर्यानु आरदानुसन्धानेन मन्त्रवीर्यानुभवः मातृकाणां मातृका व्याप्त्यनुस्मरणार्थे न्यासविधानं वर्तते अनेन मन्त्रवीर्याधानम् अपि भवति एतत् स्वतन्त्रतया कर्तव्यं मातृका व्याप्ति अनुस्मरणार्थे मातृकायाः व्याप्तेर अनुस्मरणार्थे तु न्यासविधौ स्यात् मातृकाक्षराणि तत्र तद्दिनम् अस्माभिः मीमांसितं किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसं हरित्वम् आदन्त हिमकरशिलामूर्तिमिव यः यस्य अपरः वर्तते सवित्रीभिर्वाचां मूर्ति वर्तते सवित्रीभिर्वाचां सकर्ता काव्यानां भवति महतां भङ्गिसुभगैर्वचोभिर्वाग्देवी वदनकमलामोदमधुरैः तत्र सवित्रीभिर्वाचां हिमकरशिलाभङ्गिरुचिभिः अष्टवाग्देवतानां तत्र अत्र प्रसङ्गः वर्तते अष्टवाग्देवतासु एकैकस्य वर्णस्य कतिचित् लक्षयोजनमण्डलपरिमितं योजनपरिमितं मण्डलं भवति अर्थात अकारादि क्षकारांत मातृकाक्षराणि संपूर्णं ब्रह्मांड जातं व्याप्नोति अर्थात येषां मण्डलं यत् दीर्घं भविष्यति तस्मिन् सर्वं ब्रह्माण्डं तस्मिन् एव निमङ्क्ष्यते तो अत्र अत एव एतेषां मातृका Kaya para papakyan nila da. Pwede ay virasi. मातृका व्याप्ते Roni de ko pwede. ज्ञा- यदि पुनस्तत्तन मंत्र विभूत्यर्थं तदा तत्तत मंत्र Pwede. मातृकान्यासानन्तरे अनन्तरम् एतत् कार्यम् इति अलम् इत्यादि स्थूलविषयो Bijan podo. स्थूलविषयोपसंहारः एतावता चत्वारि आसन् विषयाः तत्र स्थूलविषयः एतावता मीमांसितम् अन्यद् अपि एवं विधं शक्यं वक्तुम् इति अलम् इत्यनेन सूचितम् यत्र अस्य निस्तर एव नास्ति बहुविधं वर्तते यथा अनन्ता वै वैदाः तद्वद् आगमशास्त्रस्यपि वाचां कश्चित् नास्ति क्वचिदस्याः परमं जगाम इति रीत्या अलम् इत्यनेन सूचितम् अन्यदपि एवं विधं शक्यं वक्तुं तेन सप्तभिर्वर्णवर्गैः इति षडध्वप्रजयोऽपि सूचितः षडध्वप्रजयः किं वर्णपदमन्त्राः त्रयः प्रत्यक्षा मन्त्रवर्गा कलातत्त्वभवनानि च त्रयः अपरोक्षाः तत्तत् समष्ट्यात्मको मूलवर्णाङ्गरूपः सप्तमो वर्गः षडध्व प्रयोगे षडध्वम और मूलवर्णाङ्ग रूपम सप्तमः इति आहत्य सप्त षडध्व प्रजयः सूचित अन्यथा तु सप्त मंत्रवर्गेभ्यः सप्तमन्त्रवर्गेभ्यः षडध्व इत्यस्य षडध्व प्रचय कथं सूच्यते तो सप्तमः सप्तवर्णी सप्तमः वर्णः मूलवर्णाङ्गरूपः सप्तमो वर्णः समष्ट्यात्मकः तथा विधैः वर्णवर्गैर्विरचित तत्तद् उचिता अवयवैः अवयव इति तस्या बुद्धिगतत्वादपि कलाभिरवयवैरित्यादि वर्णोपपत्तिः लिपिन्यासे कृते च अयं न्यासः कलाभिः तत्र कलान्यासः लिपिन्यासानन्तरं इ कलाभिन्यासः कृते यद्यपि षडध्वानो देवता विग्रहगतः षडध्वान्तरवर्तिनः देवता मूर्तापि सन्ति तथापि व्यष्टिसमष्ट्योरभेदात् साधकविग्रहेऽपि नामा अवयवादिदेवता दैवम् अभिधानोपपत्तिः तानि चेति शून्यात्मने नमः स्पर्शात्मने नमः इत्यादयो मन्त्राः इच्छादीन्यपि मध्यमान्तर्गतान्येव प्रसरपुष्पाञ्जलौ यद्वक्षते वामाये ज्येष्ठाया इत्यादि ततो अर्थात् उभयत्रापि स्थानादिविकल्पो वैखरीन्यासात् पूर्वम् एव वैखरीन्यासः स्थूलन्यासः वैखरी भवति स्थूलं पश्यन्ती भवति सूक्ष्मं मध्यमा भवति सूक्ष्मं
पश्यन्ति भवति कारणम् और परा भवति सामान्यम्। तो पश्यन्ति मध्यमा वैखरी इत्यमुना क्रमेण अयं न्यास इति भावः। तो यद्यपि आगमशास्त्रे परादिन्यासः पृथक्तया वर्तते, तथापि अत्र अस्मिन् ग्रन्थस्य सम्बन्धविधेयप्रयोजन इत्यादीन् उद्दिश्य विषय इति अधिकृत्य चतुर्विधो विषयः तत्र स्थूल सूक्ष्म कारण और चतुर्थः भवति सामान्यं। तत्रैव परा पश्यन्ति मध्यम परा मध्यमा परा पश्यन्ति मध्यमा और वैखरी इति एतेषां तत्तत् न्यासस्थानादिपूर्वकं न्यासः भवति परादिक्रमेण। अत एव इच्छादीनामपि मध्यमान्तर्गतानि दुर्ज्ञान इच्छा क्रिया चित्परा इत्यादीनां प्रसरपुष्पाञ्जलौ यद्वक्ष्यते वामा ज्येष्ठा ततो अर्थात् उभयत्रापि स्थानादिविकल्पो वैखरीन्यासात् पूर्वम्। वैखरी विश्वेदो हि शरीरम् अपि विश्वान्तरवर्ति शरीरम् विश्वान्तरवर्ति विश्वं शरीरे न्यासादिभिः शरीरं विश्वान्तरवर्ति जगत्काये कृत्वा तदभिहृदये तच्च पुरुष एवं न्यासा अस्मिन् श्लोक पठितेन विधानेन न्यासादिकं न्यासादि विधानं सम्यक् अधिगम्यते। जगत्काये कृत्वा शरीरं शरीरे जगत् अर्थात् षट्त्रिंशत्तत्त्वात्मकं जगत् स्वशरीरे न्यस्य षट्त्रिंशत्तत्त्वात्मके यद्वा षडध्वात्मके प्रपञ्चे शरीरबुद्धिं तस्य शरीरम् आत्मा दृश्यं शरीरं षट्त्रिंशत्तत्त्वात्मकं प्रपञ्चम् अस्य सिद्धस्य शरीरं भवति और अर्थान्तरूहे शरीरं शरीरे अस्य षडध्वानां तत्र न्यासः भवति। षडध्वा प्रपञ्चः स्वशरीरे एव न्यस्यते। तो एवं उभयत्रापि स्थानादिविकल्पो वैखरी न्यासात् पूर्वं वैखरी विश्वविग्रह इति प्रसिद्धं। तो शरीरे विश्वस्य विन्यासं भवति और वैखर्याः विन्यासं भवति। एतावता स्थूलस्य स्थूल सूक्ष्म क्रम अत्र क्रमेण अयं न्यास इति भावः तत्र वैखरी इति तदर्थक्रम बलीयान् भवति इति न्यायेन आदौ वैखरी स्थूलत्वात् मध्यमा सूक्ष्मत्वात् पश्यन्ति कारणत्वात् परा सामान्यात् एवं चतुर्विधन्यासः विपरीतक्रमेण ऊहनीयः। मातृकान्यासविधौ च एवं न्यासः स्यात्। तत्तत् मन्त्रन्यासविधौ तु मूलपुटितमातृकान्यासात् पूर्वम् एते परादिन्यासाः स्युः। तो ये परादिन्यासाः मातृकातः पूर्वमेव स्यात् अथवा भूषणन्यासानन्तरम् एतत् न्यासचतुष्टयं कार्यं भूषा मालिनी इत्यादि न्यासे चतुर्विंशतिन्यासाः भवन्ति। भूषा मालिनी इत्यादि भूषणन्यासानन्तरम् एव ये न्यासचतुष्टयं परा पश्यन्ति मध्यमा वैखरी अथवा वैखरी मध्यमा पश्यन्ति परा इत्यादि न्यासाः क्रियन्ते। किन्तु तदा जपपूजावसाने गुणतियोगात् पूर्वं वैखरी मध्यमादिक्रमेण संहाररीत्या इति न्यासाः स्युः। तपो उपजयादि शब्दवाच्यम् इति स तपो तप्यत तपसा चीयते ब्रह्म इत्यादि प्रसिद्धिरुक्ता। कारणात्मन सामान्यम् एव तावत् कारणम्, किन्तु तस्य सृष्ट्यादि उन्मुखं यदरूपं तत्कारणाकारिभिः कारा अभिव्यक्ते तत्कारणाकाराभिव्यक्तेः तथा व्यपदेशं भवति इति भावः। सृष्ट्यादि उन्मुखम् इत्यादि शब्देन संहार इति संहार फलोत्पत्त्यादिग्रहणं भवति। शाश्वतत्वं यः व्यावहारिकम् इति आदिसर्गादीति ब्रह्मसर्गप्रलयाभिधाने अभिप्रायेण आदि महा इति विशेषणोपपादनं यदा सदादि रूपत्वात् च इति परस्परव्यावृत्तेषु घटपटादि अर्थेषु ये अस्य ये किं भवति ये शिवं मणिजी न सन्ति परस्परव्यावृत्तेषु घटस्थाने पटाभावः पटस्थाने घटाभावः वृत्ति व्यासज्यवृत्त्या महासत्ता घटपदाद्यर्थेषु अनुवित्ततया अनवच्छिन्नत्वात् सदादिरूपत्वं सत्तामात्रमपि शाश्वतं भवति। अतैव महासत्ता इति विवदिष्यते। शाश्वता महासत्ता देशकाला विशेषिणी महासत्ता इति
शाश्वतं भवति एवं चिदानन्दयोरपि ज्ञेयम् अथ परा तदर्थात्मकं सामान्यरूपं विषयम् आह इत्यन्वय आत्मा विभक्तान्तर्मुखकारणात्मकम् इति देवतात्मनः स्वरूपस्य एतद् द्वैतनिर्वाहकं यत् शक्तिमात्रं तत्र प्रलयदशायां स्वादिष्टानुचितरूपतो न विभक्तं तत् इतः अग्रे श्वः इदानीं केवलं अविधानम् अविधानं विषयः अत्र मीमांसते विषयश्च भवति स्थूलं सूक्ष्मं कारणम् और सामान्यं तेषां वैखर्यादिभ्यः अन्वयः कृते सति न्यासादीनाम् अत्र समन्वयः क्रियते और तदनन्तरं भवति अविधानं प्रयोजनं किं शारदाम्बिकायाः वाग्देवतायाः उपासनया ऐहिकम् आमुष्मिकं च उक्ति भोगः मोक्षश्च शारदाम्बिकायाः उपासनया प्राप्यते इति श्वः विचारयिष्यामः। ओम नमोऽहं पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने ओम नमः शिवाय सततं पंचकृत्यविधायिने चिदानन्दघनस्वात्मो परमार्थावभास नारायण See?